सामवेदसंहिता चतुर्थी दशथिः ॐ यज्ञायज्ञावो अग्नये गिरा गिरा च दक्षसे प्रप्रवयममृतं जातवेदसं प्रियं मित्रं न शंशिशम् ओम पाहिनो अग्नयेकया पाह्युतद्वितीयया पाहिगे भिस्तिस्र भेरु चांपते पाहिचतस्र ओम ब्रह्म भेर अग्ने अच्छि भेरि शुक्रेना देवशोचिशा भरत पावकदीधिः ॐ त्वे अग्ने स्वाहुतप्रिया सह सन्तु सूरयः यन्तारो ये मघवानो जनानां मूर्वं दयन्त गोनाम् ॐ अग्ने जरितर्विष्पतिस्तपानो देवरक्षसः अ्रोशिवान्हपते महाअसि दिवस्वायुर्दुरोणयु अवस्वुश्च्च्च्च्च्चि राधो अमर् आदशुषे वेदो वहात्वमद्या देवा उशर्बुध ॐ त्वं नश्चित्रवूत्यावसो राधांसिचोदय अस्य रायस्त्वमग्नेरथीरसि विदागाधं तु ते चुनः ॐ त्वमित्सप्रधास्यग्नेत्रातर्हृतः कविः त्वां विप्रासः सह आविवासन्ति वेधसः ॐ आ नो अग्ने वयोवृधं रयिं पावकशंस्यं रास्वाचना उपमाते पुरुःस्पृहं सुनीतिसुयशस्तरम् ॐ यो विश्वादयते वसुहोता मन्त्रो जनानां मधोर्न पात्रा प्रथमान्यस्मै प्रस्तो मा